ब्रिजभूषण ओझावर्यान् निवेदयामि यत् ते स्ववचोभिः अस्मान् उद्बोधयन्तु। बैठ के बोल दीजिए, उपविश्य अपि वक्तुं मूकं करोति वाचालं पंगुं लंघयति यत्कृपातमहं वन्दे परमानन्दमाधवम्। केंद्रीय संस्कृत विद्यालयानां संयुक्त तत्त्वावधाने समायोजिते अस्मिन् रूपे उत्कर्ष महोत्सवे समागत्य भवतां समेषां विदुषां दर्शनं च वाप्य आत्मानं इदानीं सत्रे अस्मिन् समुपस्थिताः सन्ति अस्माकं पूज्याः कर्नाटक संस्कृत विश्वविद्यालयस्य कुलपतयः अस्य सत्रस्य अध्यक्षाः अत्रैव राजन्ते अस्माकं पूज्याः सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य कुलपतयः त्रिपाठिवर्याः अस्माकं समेषां काशिस्थानां श्रद्धास्थानानि संस्कृत भारती द्वारा संचालितायाः अखिल भारतीय सलाका परीक्षायाः संयोजकाः पूज्याः गुरवः प्रोफेसर कृष्णकांत शर्माणः अत्र देदीप्यन्ते दरभंगा संस्कृत विश्वविद्यालयस्य मनीषिणः वैयाकरणाः धर्मशास्त्रज्ञाः कुलपतयः शशिनाथ झावर्याः तथैव अत्र सन्ति अस्माकं पूज्याः पूर्णप्रज्ञ विद्यापीठस्य प्राचार्याः प्रोफेसर ए.वी. नागसम्पिगे महोदयाः पुनश्च इदानीम् अत्र समागताः अस्माकं भ्रातृकल्पाः अभिनेतारः महान्तः विद्वांसः किं विशिष्य अहं वच्मि व्याकरणशास्त्रमधिकृत्यैभिः तत्र अध्ययनं कृतं संस्थानस्य आदर्शविद्यापीठे। अतः इमे मनोज जोशी महोदयाः न केवलम् अभिनेतारः अपि तु संस्कृतविद्वांसः अपि सन्ति। अथ च अस्माकम् अनुजकल्पाः देवानन्द शुक्लवर्याः अन्ये सर्वेपि समुपस्थिताः अत्र संस्थानसम्बद्धाः आचार्याः छात्राः इदानीं सन्ति नव अस्माकं पूज्याः गङ्गानाझा परिसरस्य निदेशकाः त्रिपाठिवर्याः। अस्तु समयाभावात् अधिकं नाहं वच्मि। इदानीं विषयः वर्तते शास्त्ररक्षा बीजरक्षा। अस्य विषयस्य विश्लेषणं भवद्भिः सर्वैः स्वस्वरीत्या कृतं वर्तते। संक्षेपेण यदि दृश्यते शास्त्रस्य रक्षा बीजस्य रक्षा। यतो हि अहं वैयाकरणः नैयायिकः एतावता संक्षेपेण किमपि वक्तुं शक्यते। तत्र शास्त्ररक्षणेन बीजरक्षणं तदा इदं चिन्तनं समायाति कीदृशं बीजं किञ्च मूलकारणं यस्य रक्षणम् अस्माभिः शास्त्ररक्षणेन कर्तुम् इष्यते। तर्हि अस्य व्याख्यानं विविधप्रकारैः इदानीं विद्वद्भिः कृतमासीत्, किन्तु अत्र विशिष्य द्वेधा व्याख्यानम् अत्र कर्तुं शक्यते। यथा गुरुचरणैः प्रोक्तं या खलु अस्माकं भारतीयता अस्माकं भारतीया संस्कृति या सनातन परंपराः यानि खलु अस्माकं ज्ञान विज्ञानानि तेषां सर्वेषां विज्ञानानां मूलं कारणं बीजं यदस्ति तत् शास्त्रे वर्तते। एतावता शास्त्रस्य रक्षणं यदा भवति तदा भारतीयतायाः भारतीय संस्कृतेः तत्र अस्माकं यद् ज्ञानं विज्ञानं तेषां सर्वेषां बीजस्य रक्षणं भवति। एकं व्याख्यानम् इदं कर्तुं शक्यते। द्वितीयं व्याख्यानं संस्कृतवाङ्मये किमपि पदं कुत्रापि स्थापयितुं शक्यते। शास्त्ररक्षा बीजरक्षा इत्यत्र न्यायदृष्ट्या पश्यामश्चेत् एकत्र शास्त्ररक्षाम् उद्दिश्य बीजरक्षात्वं विधीयते अथवा बीजरक्षा शास्त्ररक्षा। तर्हि किम् अस्त बीजरक्षणेन कथं शास्त्ररक्षणम्? इदानीम् अस्माकं यावन्ति शास्त्राणि सन्ति तावन्ति सर्वाणि पुष्पितानि फलितानि च सन्ति आसन्। इदानीं प्रायेण तादृशी स्थितिः न वर्तते। अतः पुराकाले पुष्पितानि फलितानि यानि अस्माकं व्याकरणादीनि शास्त्राणि तेषां सर्वेषां शास्त्राणां यद् बीजं मूलग्रन्थः यथा व्याकरणं तस्य मूलग्रन्थः अष्टाध्यायी, न्यायशास्त्रे न्यायसूत्रं मीमांसासूत्रम्। अतः एतेषां सर्वेषां शास्त्राणां यद् मूलं तद् मूलमपि इदानीं रक्षते चेत् अवश्यमेव शास्त्राणां रक्षणं भवितुमर्हति। अतएव एका विदुषी
अत्रैव छत्तीसगढ़ राज्ये निवसति अस्माकं मातृकल्पा दीक्षित पुष्पावर्या। सा सर्वदा वदति संपूर्णं व्याकरणं व्याख्यान रूपं पठ्यते चेत् जीवनं व्यर्थं गच्छति। तेन व्याकरणे अस्माभिः साफल्यम् अवाप्तुं न शक्यते, किन्तु व्याकरणस्य यस्तावत् मूलग्रन्थः अष्टाध्यायी रूपः स ग्रन्थः यदि समग्रतया पठ्यते, यद् विज्ञानम् अष्टाध्याय्याः तेन विज्ञानेन साकं यदि पठ्यते नूनमेव व्याकरणम् अस्माभिः पठितुं शक्यते। अत्र प्रथमं यद् व्याख्यानम् आसीत् शास्त्ररक्षणेन बीजरक्षणं। शास्त्र नाम किं? तत्र अस्माभिः सर्वैरपि प्रोक्तं वस्तुतः शास्त्रं तु एकमेव वेदः। तस्य वेदस्य उपकारकाणि तदर्थ प्रतिपादकानि यानि स्मृत्यादीनि अंगानि वा तानि अपि तदुपकारकत्वेन तत्र शास्त्राणि उच्यन्ते। अतः शास्त्ररक्षाणां वेदरक्षा। वेदरक्षया अस्माकं सर्वेषां मूलकारणानां रक्षणं भवितुमर्हति। यतोहि इदानीं विज्ञानं प्रति आधुनिकं ज्ञानं प्रति सर्वेषां काचित् महती प्रीतिः अस्माभिः अवलोक्यते। सा प्रीतिः तदा वर्धते यदा अस्माभिः शास्त्राणि पठ्यन्ते। नाहं ब्रवीमि, भगवान् मनुः ब्रवीति, एकत्र सः वदति यथा यथा शास्त्रं यथा यथा हि पुरुषः शास्त्रम् अधिगच्छति तथा तथा विजानाति विज्ञानं चास्य रोचते। अस्य रोचते विज्ञानमिति पंक्तिः। यद्यपि इदं वाक्यं व्याकरणदृष्ट्या शुद्धम् अशुद्धं वा अत्र व्याख्यानं द्वयमस्ति। वस्तुतः अस्मै विज्ञानं रोचते यथा मह्यं तत्र ग्रन्थः रोचते। अत्र काश्याम् एकदा मम ग्रन्थः रोचते इति केनापि पृष्टम्। इदं वाक्यं शुद्धं वा शुद्धं वा इति चिन्ता आसीत्। तत्र भट्टोजी दीक्षितरीत्या इदं वाक्यं शुद्धं। मम ग्रन्थः रोचते। कथं? तत्र कर्मकारकस्य बाधकमिदं सम्प्रदानम्। यदा कर्मणः सम्बन्धित्वविवक्षा तदा तु कर्मणः प्राप्तिर्व नास्ति। अतः तदपवादभूतं सम्प्रदानमपि न प्राप्तमिति रीत्या तत्र अस्य रोचते इति वक्तुं शक्यते। किन्तु एके विद्वांसः मैथिलाः सन्ति, महान् विचारः तैः कृतः। तत्र दीनबन्धु झा महोदयेन तेन महता प्रयत्नेन लिखितं। वस्तुतः इदं सूत्रं शेषष्ठ्याः बाधकं। यदि शेषष्ठ्याः बाधकं तर्हि इदं वाक्यं आर्षवचनं। यतोहि षष्ठीं प्रबाध्य इदं सम्प्रदानं प्रवर्तते। अस्तु, तर्हि यः शास्त्राणि पठति तस्य किञ्चित् विज्ञानम् अधिकं भवति। तेन विज्ञानं प्रति तस्य रुचिः जायते। अनेन अथ च पुनरपि तत्रैव एकं पद्यम् अन्यदपि आगतं वेदविषये। सः वदति वस्तुतः यः धर्मः मनुना प्रोक्तः अस्ति तस्य किञ्चित् नास्ति। वेदे यः अभिहितः सैव धर्मः तेन प्रोक्तः। अतः सर्वविज्ञानमयो हि सः अर्थात् वेदः। एतावता किम् आयातम्? इदानीं वेद प्रतिपादितं यद् ज्ञानं बीजरूपं मूलरूपम् आसीत् तदेव अग्रे वर्धितम् इदानीमपि अस्ति, किन्तु तस्य रूपम् इदानीं किञ्चित् विकृतमस्ति। पश्यतु, इदानीं रसायनशास्त्रं, भौतिकशास्त्रं, चिकित्साशास्त्रं, विविधानि आधुनिकानि शास्त्राणि सन्ति। तेषां सर्वेषां मूलम् अस्माकं संस्कृते वर्तते। यथा अस्माकं कुलपतिवर्यैः प्रोक्तमासीत् गुरुत्वाकर्षणसिद्धान्तः तत्र न्यायशास्त्रे वर्तते। अस्माभिः आयुर्वेदः पठ्यते, पुनश्च धनुर्विद्या, इदानीं तत्र आर्किटेक्ट्, वस्तुतः संस्कृते एव निहितं। गणितं दृश्यतां, कीदृशम् अस्माकं गणितम् आसीत्, किन्तु अस्माभिः तन्न पठ्यते। पुनश्च इदानीं किमस्ति, यत्किमपि वयं पठामः अस्माकं सर्वकारेण इतः पूर्वं किं कृतम्, आक्रान्तैरपि किं कृतं, यद् अस्मदीयम् आसीत्, यद् अस्माभिः पठनीयम् आसीत् तस्य कृते प्रोत्साहनम् अस्माभिः तथा न लब्धं। किन्तु इदानीं सौभाग्यम् अस्माकम्, इदानीं तादृशः सर्वकारः, तादृशः समाजः, तादृशाः विद्वांसः इदानीं समुपस्थिताः सन्ति। इदानीम् एकेन विदुषा इदानीं प्रोक्तं कथम् इदानीम् अस्माभिः पाठनीयं। परिष्काराः अस्माभिः प्रायेण सर्वे अधीताः। व्याकरणशास्त्रे मुख्यतया यावन्तोऽपि परिष्काराः प्रतिपादिताः ते क्रमेण अस्माभिः अधीताः।
किन्तु किं भवति तस्मिन् काले एकं परिष्कारं पाठयितुं गुरूणां कृते मासद्वयं मासत्रयं वा अपेक्षितं भवति। तदा आवश्यकं नास्ति। इदानीं पीपीटी द्वारा आधुनिक यन्त्रद्वारा यदि सब परिष्कारः पाठ्यते, कुत्र घटकत्वं, कः सम्बन्धः, कुत्र तिष्ठति, यथा इदानीं साधुबोध प्रक्रिया तत्र कुलपतिवर्यैः प्रोक्तः बहु सम्यक् न्यायरीत्या सर्वं प्रतिपादितं। किन्तु इदानीं नीलत्वं किमस्ति, अवच्छिन्ना प्रकारता कुत्र अस्ति, पुनः अभेदसम्बन्धः अस्ति, प्रकारो वा अस्ति, केन प्रकारेण कुत्र गच्छति, एतत् सर्वं दृश्यम् उपकरणम् आधारीकृत्य यदि अस्माभिः पाठ्यते तदा छात्राणां रुचिर्भवति। किञ्च आधुनिकं यत्किमपि पश्यतु, इदानीम् अस्माकम् आयुर्वेदशास्त्रस्य का गतिरासीत्, अस्माकं योगस्य का गतिरासीत्, किन्तु एकेन युगपुरुषेण इदानीं तादृशः तस्य प्रचारः प्रसारः कृतः। सर्वत्रैव देशे विदेशे योगं प्रति आयुर्वेदं प्रति समेषां समादरः सञ्जातः। अतः तादृशाः विद्वांसः अत्र भवेयुः। यथा अस्माकं कुलपतयः अत्र राजन्ते, एतेषां वैदुष्यम्, एतेषां छात्राः अस्माभिः दृष्टाः, इमे सर्वे दत्तजीवनाः। अतः अस्माभिः तादृशैर्भाव्यं, नो चेत् केवलं बीजरक्षणं तु भवति, किन्तु बीजात् परम् अंकुरः इष्यते, तस्य फलवनम् इष्यते, फलं च इष्यते। यद्यपि अहं मन्ये इदानीं सर्वमस्ति, इदानीं यः कश्चनपि व्यवहारः अस्माभिः सम्पाद्यते स सर्वोऽपि व्यवहारः संस्कृतमयः, शास्त्रमयः। केवलं स जनः बोधनीयः। इदानीं मिथिला परम्परायां क्वचित् एकं वाक्यं श्रुतं, मिथिला परम्परातः अवगन्तव्यं। तर्हि किमिदम् अस्माभिः कल्प्यते, यत् तत्त्वम् अस्माभिः प्रत्यक्षतः श्रुतौ न मिलति, सा श्रुतिः विच्छिन्नाः, संसः विच्छिन्न इति कल्प्यते। तर्हि सर्वमपि आधुनिकं ज्ञानं, विज्ञानं, भारतीयत्वम्, एतेषां सर्वेषां यत् बीजं, मूलं कारणं, तत्सर्वमपि कारणं वेदे वर्तते। अतः अस्माभिः वेदस्य दोहनं कार्यम् एकत्र प्रोक्तम् अस्ति राजशेखरेण। एकं पद्यं बहु सम्यक् तेन उक्तं, बहु न वदामि यतोहि इदानीं तत्र काव्यमीमांसाकारेण राजशेखरेण प्रोक्तं, नमस्तु तस्यै श्रुतये यां दुहन्ति पदे पदे ऋषयश्च शास्त्रकाराश्च कवयश्च यथामति। तर्हि वेदे सर्वमस्ति। किमस्ति, विद्वांसः मैथिलाः सन्ति, महान् विचारः तैः कृतः। तत्र दीनबन्धु झा महोदयेन तेन महता प्रयत्नेन लिखितं। वस्तुतः इदं सूत्रं शेषष्ठ्याः बाधकं। यदि शेषष्ठ्याः बाधकं तर्हि इदं वाक्यं आर्षवचनं, यतोहि षष्ठीं प्रबाध्य इदं सम्प्रदानं प्रवर्तते। अस्तु, तर्हि यः शास्त्राणि पठति तस्य किञ्चित् विज्ञानम् अधिकं भवति, तेन विज्ञानं प्रति तस्य रुचिः जायते। अनेन अथ च पुनरपि तत्रैव एकं पद्यम् अन्यदपि आगतं वेदविषये। सः वदति, वस्तुतः यः धर्मः मनुना प्रोक्तः अस्ति तस्य किञ्चित् नास्ति, वेदे यः अभिहितः सैव धर्मः तेन प्रोक्तः। अतः सर्वविज्ञानमयो हि सः अर्थात् वेदः। एतावता किम् आयातम्, इदानीं वेद प्रतिपादितं यद् ज्ञानं बीजरूपं मूलरूपम् आसीत् तदेव अग्रे वर्धितम् इदानीमपि अस्ति, किन्तु तस्य रूपम् इदानीं किञ्चित् विकृतम् अस्ति। पश्यतु, इदानीं रसायनशास्त्रं, भौतिकशास्त्रं, चिकित्साशास्त्रं, विविधानि आधुनिकानि शास्त्राणि सन्ति। तेषां सर्वेषां मूलम् अस्माकं संस्कृते वर्तते। यथा अस्माकं कुलपतिवर्यैः प्रोक्तम् आसीत्, गुरुत्वाकर्षणसिद्धान्तः तत्र न्यायशास्त्रे वर्तते। अस्माभिः आयुर्वेदः पठ्यते, पुनश्च धनुर्विद्या, इदानीं तत्र आर्किटेक्ट्, वस्तुतः संस्कृते एव निहितं। गणितं दृश्यतां, कीदृशम् अस्माकं गणितम् आसीत्, किन्तु अस्माभिः तन्न पठ्यते। पुनश्च इदानीं किमस्ति, यत्किमपि वयं पठामः, अस्माकं सर्वकारेण इतः पूर्वं किं कृतं, आक्रान्तैरपि किं कृतं, यद् अस्मदीयम् आसीत्, यद् अस्माभिः पठनीयम् आसीत्, तस्य कृते प्रोत्साहनम् अस्माभिः तथा न लब्धं। किन्तु इदानीं सौभाग्यम् अस्माकम्, इदानीं तादृशः सर्वकारः, तादृशः समाजः, तादृशाः विद्वांसः इदानीं समुपस्थिताः सन्ति। इदानीं
एकेन विदुषा इदानीं प्रोक्तं कथम् इदानीम् अस्माभिः पाठनीयं। परिष्काराः अस्माभिः प्रायेण सर्वे अधीताः। व्याकरणशास्त्रे मुख्यतया यावन्तोऽपि परिष्काराः प्रतिपादिताः ते क्रमेण अस्माभिः अधीताः। किन्तु किं भवति तस्मिन् काले एकं परिष्कारं पाठयितुं गुरूणां कृते मासद्वयं मासत्रयं वा अपेक्षितं भवति। तदा आवश्यकं नास्ति। इदानीं पीपीटी द्वारा आधुनिक यन्त्रद्वारा यदि सब परिष्कारः पाठ्यते, कुत्र घटत्वं, कः सम्बन्धः, कुत्र तिष्ठति, यथा इदानीं साधुबोध प्रक्रिया तत्र कुलपतिवर्यैः प्रोक्तः बहु सम्यक् न्यायरीत्या सर्वं प्रतिपादितं। किन्तु इदानीं नीलत्वं किमस्ति, अवच्छिन्ना प्रकारता कुत्र अस्ति, पुनः अभेद संबंधः अस्ति, प्रकारो वास्ति, केन प्रकारेण कुत्र गच्छति, एतत् सर्वं दृश्यम् उपकरणम् आधारीकृत्य यदि अस्माभिः पाठ्यते तदा छात्राणां रुचिर्भवति। किञ्च आधुनिकं यत्किमपि पश्यतु, इदानीम् अस्माकम् आयुर्वेदशास्त्रस्य का गतिरासीत्, अस्माकं योगस्य का गतिरासीत्, किन्तु एकेन युगपुरुषेण इदानीं तादृशः तस्य प्रचारः प्रसारः कृतः। सर्वत्रैव देशे विदेशे योगं प्रति आयुर्वेदं प्रति समेषां समादरः सञ्जातः। अतः तादृशाः विद्वांसः अत्र भवेयुः। यथा अस्माकं कुलपतयः अत्र राजन्ते, एतेषां वैदुष्यम् एतेषां छात्राः अस्माभिः दृष्टाः, इमे सर्वे दत्तजीवनाः। अतः अस्माभिः तादृशैर्भाव्यं, नो चेत् केवलं बीजरक्षणं तु भवति, किन्तु बीजात् परम् अंकुरः इष्यते, तस्य फलवनम् इष्यते, फलं च इष्यते। यद्यपि अहं मन्ये इदानीं सर्वम् अस्ति, इदानीं यः कश्चनपि व्यवहारः अस्माभिः सम्पाद्यते स सर्वोऽपि व्यवहारः संस्कृतमयः, शास्त्रमयः। केवलं स जनः बोधनीयः। इदानीं मिथिला परम्परायां क्वचित् एकं वाक्यं श्रुतं, मिथिला परम्परातः अवगन्तव्यं। तर्हि किमिदम् अस्माभिः कल्प्यते, यत् तत्त्वम् अस्माभिः प्रत्यक्षतः श्रुतौ न मिलति, सा श्रुति विच्छिन्नाः, संसः विच्छिन्न इति कल्प्यते। तर्हि सर्वमपि आधुनिकं ज्ञानं विज्ञानं भारतीयत्वम् एतेषां सर्वेषां यत् बीजं मूलं कारणं तत् सर्वमपि कारणं वेदे वर्तते। अतः अस्माभिः वेदस्य दोहनं कार्यम् एकत्र प्रोक्तम् अस्ति राजशेखरेण। एकं पद्यं बहु सम्यक् तेन उक्तं, बहु न वदामि यतोहि इदानीं तत्र काव्यमीमांसाकारेण राजशेखरेण प्रोक्तं, नमस्तु तस्यै श्रुतये यां दुहन्ति पदे पदे ऋषयश्च शास्त्रकाराश्च कवयश्च यथामति। तर्हि वेदे सर्वमस्ति। किमस्ति? इदानीं प्रायोगिकं ज्ञानं नास्ति। इतः पूर्वम् आयुर्वेदस्य सर्वे वदन्ति योगः पूर्वमासीत्, आयुर्वेदः पूर्वमासीत्, वास्तुशास्त्रं पूर्वमासीत्, गणितम् अस्ति सर्वं, किन्तु तस्य प्रयोगः कुत्र? प्रयोगशाला अपेक्षिता। यदि परिणामः नास्ति तर्हि शास्त्रमस्ति, शास्त्रे बहु अस्ति, यद् बहिरस्ति तत्सर्वं वेदे अस्ति, विमान् वदतु, तेन किमपि न भवति। अतः इदानीम् आवश्यकता वर्तते यद् व्याकरणं, ज्योतिषम्, अन्यानि यानि अस्माकम् अङ्गानि आहुषित वेदे। पश्यतु, यदि आदिमः ग्रन्थः ऋग्वेदः, ततः एव सर्वे व्यवहाराः सञ्जाताः, तर्हि इदानीन्तना व्यवहाराः ये सन्ति तेषामपि मूलम् अस्माकं वेदः, अस्माकं संस्कृतम्, अस्माकं साहित्यम्, अस्माकं शास्त्राणि। अतः अस्य वचनस्य द्वेधा व्याख्यानम् अस्माभिः चिन्तितम्। अस्माकं भारतीयतायाः बीजं यदस्ति तस्य रक्षणं शास्त्ररक्षणेन भवति, अथवा शास्त्राणां यद् बीजं मूलग्रन्थः। अतएव अस्माकं गुरुचरणैः पंडित मणिद्राविड महोदयैः सर्वदा किं क्रियते, आदौ मूलग्रन्थाः पाठ्यन्ते। कास्यां क्वचित् क्वचित् किं भवति, कश्चन भागः अधीतः अन्यं भागं त्यजति, किन्तु तस्य सकाशे न भवति। यः कश्चनपि ग्रन्थः आरभ्यते स ग्रन्थः आदितः आन्तं यावत् पठनीयः। मन्येऽहं सन्ति विद्वांसः बहवः, किन्तु यादृशः त्यागः इदानीं तेषां वर्तते, यादृशी पाठन शैली, सा शैली वर्तते किन्तु न्यूना वर्तते। इदानीं सा शैली आदरणीया। अन्यथा एकस्मिन् दिने अस्माभिः पाठ्यते, अपरस्मिन् दिने न पाठ्यते, स छात्रः स्वयमेव गच्छति। अथवा स्वस्य बोधः नास्ति, किमपि किमपि उच्यते चेत् विषयः कश्चन अन्यः, उच्यते किञ्चित् अन्यः, तस्य विरागः भवति।
नैव शृणोति सः भवदीयं वचनं यथा कथञ्चिदपि प्रयत्नः क्रियताम् एतावता अस्माभिः यादृशस्य शिक्षकस्य आवश्यकता वर्तते। यादृशः शिक्षकः कविना कालिदासेन वर्णितः बोधः अपि स्यात् प्रेषणकौशलमपि स्यात् तादृशैः शिक्षकैः भाव्यं नूनमेव शास्त्ररक्षणं तेन अस्माकं भारतीयतायाः मूलकारणस्य रक्षणं भवितुमर्हति। इदानीं भवद्भिः सर्वैः अस्माकं कृते समयः दत्तः। विशिष्य अध्यक्षाः अस्माकं गुरुकल्पाः अत्र सन्ति धर्ममहोदयाः अन्ये सर्वे विद्वांसः भवतः सर्वान् नमस्कृत्य अथ च भगवन्तं भूतभावनं विश्वनाथं च प्रणिपत्य भवतां समेषां मङ्गलं कामयमानः अत्रैव विरमामि। धन्यवादाः आचार्य। शास्त्ररक्षा बीजरक्षा इत्यस्य सत्रस्य अध्यक्षीयभाषणाय अहम् अध्यक्षवर्यान् आचार्यान् के.ई. देवनाथन् वर्यान् सप्रश्रयं सम्प्रार्थये यत् ते शवचोभिः अस्मान्